श्रावयामि। भुजङ्गप्रयात् छन्दसि वर्तते। अहो बाल्यकालः न रागो न द्वेषः न चिन्तेति काचित् न काङ्क्षेति काचन न चित्तं हि व्यग्रं स्वभावो न उग्रः कियत् सुन्दरः भो कियत् सुन्दरः सः प्रसन्नो सदा मण्डलं वै मुखस्य न छद्मो हि कश्चित् सुचित्ते हि चैषाम् न सत्यस्य भानं मृषायाः न ज्ञानं कियत् सुन्दरः भो कियत् सुन्दरः सः बाल्यकालः कियत् सुन्दरः भवति। रुदन्तः स्मयन्ते हसन्तः रुदन्ति न ज्ञातं कदा किञ्च कुर्वन्ति एते क्रियाभिः सदा भावयन्ते प्रहर्षं कियत् सुन्दरः भो कियत् सुन्दरः सः न जानन्ति रीति समाजस्य काश्चन मिलित्वा हि सर्वे च क्रीडन्ति एते न धर्मस्य जातेश्च भेदा भवन्ति कियत् सुन्दरः भो कियत् सुन्दरः सः अन्तिमः हसन्तः सुकञ्जं यथा राजते वै यथा पूर्णचन्द्रः निशायां विभाति तथेवास्ति बालस्वभावो हि मित्रं कियत् सुन्दरः भो कियत् सुन्दरः सः। धन्यवादः।